अस्तु। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु, सर्वेषाम् अस्मिन् वर्गे स्वागतम्। अद्य वयं किञ्चित् मिश्रित अभ्यासान् कुर्मः। प्रथमं तत्र सुभाषितानि अस्माभिः पठितानि आसन्, तानि किञ्चित् अग्रे नयामः। अपि च अन्वयरचनायाः विषये एकं भगवद्गीता श्लोकं चित्वा तस्य अन्वयरचनामपि कुर्मः। अन्ते किञ्चित् विशिष्ट अंशाः इति लकाररूपाणि इत्यस्मिन् विषये इतोपि चर्चां कुर्मः किञ्चित्। अस्तु, तर्हि कक्षायाः प्रारम्भं कुर्मः। अहं मम दृश्यं संविभाजयामि। गतकक्षायां वयं सुभाषितानि पठितवन्तः। इदानीं प्रथमं किञ्चित् तत् अग्रे नयामः। पञ्च सुभाषितानि पठितवन्तः। पञ्च सुभाषितानि वा? पञ्च। अत्र अस्तु, भवन्तः मम दृश्यं द्रष्टुं शक्नुवन्ति वा? आं महोदय। अस्तु, अत्र एवम् अस्तु। एतदपि कृतवन्तः इति स्मरामि। तर्हि आम्, अत्र स्थगितवन्तः इति चिन्तयामि। तर्हि पञ्च सुभाषितानि पुस्तके कुत्र अस्ति? तृतीयायाम् अध्याय्यां पेज् 51। अस्तु, तर्हि एकः वा एका वा पठतु अद्य। अस्तु, सूर्यमहोदय नमस्काराः। कृपया भवती एतत् सुभाषितं पठितुं शक्नोति वा? आं महोदय। नमस्कारः महोदय। नमस्कारः। गतकक्षाद्वयम् आगन्तुं न शक्नोमि। शुक्रवासरे आसीत् किल? आम्, अहं समयपरिवर्तनं कृतवान्। अस्तु। आयत्यां गुणदोषज्ञः तदात्वे क्षिप्रनिश्चयः अति किं महोदय? निश्चयः क्षिप्रनिश्चयः अतीते कार्यशेषण्यो विपता नाभिभूयते। पदच्छेदं करोमि इदानीं। कृपया। आयत्याम् एकपदम् एव इति मन्ये। गुणदोषज्ञः तदात्वे एकपदम्। तदात्वे क्षिप्रनिश्चयः अपि एकपदम्। अतीते कार्यशेषज्ञः विपता न अभिभूयते। अस्तु, उत्तमम्। अत्र क्रियापदं किम्? अभिभूयते। अभिभूयते। भूयते इत्यस्य अर्थं वयं जानीमः। अभिभूयते इत्यस्य कः अर्थः?
कोऽपि जानाति वा अभिभूयते इत्यस्य कः अर्थः इति? अभिभूयते नाम ओवर्कम् तथा अर्थः। एकनिमिषम्, अत्र किम् उच्यते इति पश्यामः। फेस् विपदा नाभिभूयते will never face any difficulty. पराजितः तथा डिफीटेड, ओवरकम, सबड्यूड, सरपास्ड इति अर्थः। तत्र अत्रापि Overcome. अत्र वस्तुतः spokensanskrit.org इत्यस्मिन् बहवः अर्थाः दत्ताः सन्ति। अतः कदापि भ्रमः जायते, परन्तु अत्र आप्टे महोदयस्य शब्दकोशे very precisely given. Always usually it is the first meaning given, and that will be suitable. अतः कृपया एतत् पश्यन्तु, बहु उपयोगाय भवति। अत्र to overcome, subdue, conquer, vanquish इति। परन्तु अत्र कर्मणि प्रयोगः किल, अभिभूयते इति कर्मणि प्रयोगः। केन अभिभूयते? विपदा विपदा अभिभूयते। विपत्काले विपदः तृतीया विभक्ति अस्ति, तत्र हलन्त शब्दः विपत् अथवा विपत्। सत्यं, विपदा न अभिभूयते इत्युक्ते तस्य कः अर्थः? विपत्काले न त्यजति। विपद् तस्य किं विपद् इत्युक्ते किं डिफिकल्टी अथवा डेंजर। he will not be overcome by the difficulty iti artha, athava difficulty will not overcome him, difficulty will not defeat him iti artha. Vipad na tam na abhibhavati, not overcome by difficulty, satyam. Astu अस्तु, अत्र तृतीया विभक्तिः कर्तृवाचकः शब्दः। So actually difficulty is the karta here. Vipada na abhibhuyate. Vipat in kartari prayoge vipat na abhibhavati. Vipat ekam पुरुषं न अभिभवति। कीदृशं पुरुषं न अभिभवति इति अत्र दत्तम् अस्ति। तथा कर्मणि प्रयोगे विपदा एकः पुरुषः न अभिभूयते इति। कीदृशः एषः पुरुषः इत्युक्ते अत्र एवं पुरुषः, कीदृशः पुरुषः इति वयं पश्यामः। इदानीं भवती गुणदोषज्ञः कीदृश गुणदोष? न आयत्यां गुणदोष, कदा गुणदोषज्ञः? आयत्यां गुणदोषज्ञः। कदा आयत्यां सप्तमी विभक्ति तत्र। अस्तु महोदय, गुणदोषज्ञः प्रथमा विभक्तिः महोदय। गुणदोषज्ञः अत्र वयम् आङ्ग्लभाषायां वदामः प्रोस् एण्ड् कान्स् इति वयं वदामः किल, अथवा अड्वाण्टेजस् एण्ड् डिसड्वाण्टेजस् इति। सः एव अर्थः अत्र। गुणदोष, गुण इत्युक्ते पासिटिव्स्, दोष इत्युक्ते नेगेटिव्स्। शब्दस्य अन्तः कः महोदय तत्र? ञः। ञः इत्युक्ते अकारान्त शब्द एव वा? सत्यम्। अस्तु, यः गुणं दोषं च जानाति सः गुणदोषज्ञः, यः सर्वं जानाति सः सर्वज्ञः। तथा उपपद उपविभक्ति इति नास्ति, उपपद तत्पुरुष समासः इति एकः समासः अस्ति। तत्र पदस्य अन्ते किमपि पार्टिकल्
वयं योजयामः ज्ञ इत्युक्ते he who knows whatever comes before that सर्वज्ञः इत्युक्ते सर्वं जानाति तथा there are many other particles we can add अत्र द इति अस्ति वरदः वरदः इत्युक्ते यः वरं ददाति सः वरदः तथा अस्तु गुणदोषज्ञः कदा गुणदोषज्ञः आयत्याम् आयत्यां सङ्कटकाले न न आयत्याम् इत्युक्ते आयति आयति इति शब्दस्य सप्तमी विभक्तिः आयति इत्युक्ते भविष्यति फ्यूचर इन द फ्यूचर इत्युक्ते क्रियमाणस्य कर्मणः करिष्यमाणस्य कर्मणः गुणदोषज्ञः इति he who knows the pros and cons of the task coming up in the future इति अर्थः आयत्याम् in the future भविष्यति इति अर्थः तदात्वे अव्ययपदं वा तदात्वे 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 at that time इत्युक्ते वर्तमानकाले इति चिन्तयन्तु तस्मिन् समये क्षिप्रनिश्चयः तदपि एकः निश्चयगुणं यः यस्मिन् अस्ति सत्यं सत्यं तत्र क्षिप्र इत्यस्य कः अर्थः सत्यं शीघ्रं क्षिप्रं अत्र एक पुनः अमरकोशे पश्यामः बहु एकनिमिषम् अत्र अत्र कुत्र अस्ति अत्र अत्र पश्यन्तु तत्र क्विक्ली इत्यस्मिन् अर्थे जवोत शीघ्रं त्वरितं लघु क्षिप्रम् अरं द्रुतं सत्वरं चपलं तूर्णम् अविलम्बितम् आशु च इति एते सर्वे शब्दाः क्विक्ली इत्यस्मिन् अर्थे उपयुज्यन्ते क्षिप्रम् इत्युक्ते क्विक् शीघ्रम् इति अस्तु क्षिप्रनिश्चयः इत्युक्ते यः क्षिप्रेण निश्चयं कर्तुं शक्नोति he who can decide quickly on the task at hand तदात्वे इति तदात्वे क्षिप्रनिश्चयः तत्क्षणे निश्चयं करोति सः आम् सत्यम् अनन्तरम् अतीते इत्युक्ते कालगमन अतीते आम् गमनकाले भूतकाले कार्यशेषज्ञः इत्युक्ते शेष इत्युक्ते रिमैन् सत्यं सत्यं कार्ये यत् आविष्टाः कार्यः सत्यं सत्यम् अवशिष्टः अवशिष्टं कार्यम् अवशिष्ट सत्यम् अवशिष्टकार्यः विपता न विभूयते अन्वयः कथम् अस्ति गुण आयत्यां गुणदोषज्ञः क्षिप्रनिक्षयः कार्यशेषज्ञः तदेव विपदा न अभिभूयते
विपदा न भवेत्। विपदा आद्यन्तं गुणदोषज्ञः तदात्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञः न अभिभूयते इति। अस्तु तर्हि अर्थः like all times, past, present, and future, right? So for tasks that have been completed, he knows what is left to be done. For the current tasks, he can take quick decisions. And for future tasks coming, he knows what is good and what is evil. Then such a person will not be bothered by any difficulties. Satyam will not be overcome by difficulty. Satyam. अस्तु भवन्तः अवगच्छन्ति किल अत्र प्रश्नाः सन्ति वा? अस्तु अत्र एतदपि कृपया पठतु सूर्य महोदय अत्र यत् आङ्ग्लभाषायां दत्तं। तात्पर्यम् a person who knows the good and evil consequences of a task to be done and can take a quick decision on an urgent matter and knows what it is still remaining of a task done will never face any difficulty. सत्यं अत्र अस्तु वस्तुतः अत्र पास्ट प्रेजेंट फ्यूचर इति दत्तमस्ति that is not given here but actually that is the meaning. तदात्वे अतीते शब्दः सप्तमी विभक्तिम् अस्ति वा अथवा अन्वय अव्ययं वा? न तदात्वे एकनिमिषं पश्यामः। सप्तमी in present urgent. अस्तु तर्हि तदात्व इत्येव प्रातिपदिकं सप्तमी विभक्ति तदात्वे time being present at that time being अतीते अपि अतीतः कालः अतीते काले सप्तमी आयत्यामपि सप्तमी विभक्ति। उत्तमम् अस्तु तर्हि अत्र इतोपि प्रश्नाः सन्ति वा नो चेत् वयम् अग्रे गच्छामः। अस्तु धन्यवादः सूर्य महोदय। इदानीं कः पठति? अस्तु परमेश्वरन् महोदयः अस्ति। परमेश्वरन् महोदय भवान् कृपया एतत् पठति वा? आं महोदय। वासुदं यः गृणयेत् सुचरितैः पितरं स पुत्रो यद् भर्तुरेव इदमिच्छति तत्कलत्रं तन्मित्रम् आवति सुखे च समक्रियं यद् एतत्त्रयं जगति पुण्यकृतो लभन्ते। यः गृणयेत् सुचरितैः पितरं स पुत्रः। किं महोदय सम्यक् न श्रूयते? यः प्रीणयेत् सुचरितैः पितरं स पुत्रः पुत्रस्य गुणं वर्णितवन्तः यद् भक्तुरेव हितमिच्छन्ति तत् कलत्रम् एव भार्यायाः गुणं भर्तुः इच्छा हितमिच्छति स कलत्रम् तन्मित्रम् आवधि सुखे च समक्रियम् आवधि सुखे मित्रं समक्रियं करोति एतत्त्रयं जगति पुण्यकृतो लभन्ते। त्रयं गुणाः पुण्यकृतो एव लभन्ते इति अर्थः। सत्यं तर्हि प्रथमं वाक्यं अन्वयं कारयित्वा वदति वा? उदाहरणार्थं अस्तु प्रथमं सन्धि विभजनं कृपया करोतु। यः प्रीणयेत् सुचरितैः पितरं सः पुत्रः यत् भर्तुरेव हितमिच्छति यत् भर्तुरेव हितम् इच्छति भर्तुः एव यत् भर्तुः एव हितम् इच्छति तत् कलत्रम् तत् मित्रम् आवधि सुखे च समक्रियं यत् एतत् त्रयं जगति पुण्यकृतः लभन्ते।
लभन्ते अस्तु उत्तमम् इदानीम् अन्वयं करोति वा प्रत्येकं वाक्यस्य अन्वयं कृपया करोतु यः प्रीणयेत् सुचरितैः पितरं स पुत्रः यः सुचरितैः पितरं प्रीणयेत् सः पुत्रः उत्तमम् उत्तमं यः सुचरितैः पितरं प्रीणयेत् सः पुत्रः सुचरितैः इत्युक्ते good acts, good deeds. सत्यं सुचरितैः चरितः मीन्स् बिहेवियर् सुचरितैः स पुत्रः यः यत् भर्तुः दट् इस् पत्युः हितमेव इच्छति तत् कलत्रम् उत्तमम् that wife who do the what is good for her husband, she is the real wife. Tat mitram abadi sugeja samakriyam yat kriyate sat tat putram. Abadi sugeja in adversity and in good times. Samakriyam yat kriyade tat mitram. उत्तमम् उत्तमम् What at good times is not leaving you. That person is mitram. Etat trayam jagadis punyagato labande. All these three people only punyagato eva labande. जगति will not get this. Jagati in the world. उत्तमं जगत् इति शब्दस्य सप्तमी विभक्ति. उत्तमम् उत्तमम् अत्र अस्तु तर्हि एकवारं धन्यवादः परमेश्वरन् महोदय बहु सम्यक् कार्यम् अहमपि एकवारं वाचयामि सः पुत्रः यः सुचरितैः पितरं प्रीणयेत् तत् कलत्रं यत् भर्तुः हितमेव इच्छति तत् मित्रं यत् आपदि च सुखे च समक्रियम् अस्ति पुण्यकृतः एतत् जगति पुण्यकृतः एव इति अध्याहर्तव्यम् एतत् त्रयं लभन्ते पुण्यकृताः किल एतत् त्रयं पुण्यकृतो पुण्यकृत् इति पुण्यकृतः इति बहुवचनरूपं सत्यं पुण्यकृतः एव एतत् त्रयमपि लभन्ते जगति अत्र अहम् एकं वक्तुम् इच्छामि अत्र पदत्रयम् अहं लिखामि अत्र प्रथमं धारः अस्तु किमर्थं बहु लघु अस्ति फाण्ट् धारः क्षम्यताम् अस्तु अत्र धाराः इत्येव बहुवचने आगच्छति चिन्ता मास्तु अनन्तरं भार्या अपि च पत्नी अनन्तरं कलत्रम् इति अत्र पदत्रयस्य एकः एव अर्थः अस्ति कः अर्थः पत्नी परन्तु पश्यन्तु धाराः इति पुल्लिङ्गशब्दः भार्या पत्नी च स्त्रीलिङ्गशब्दः कलत्रं तु नपुंसकलिङ्गशब्दः अतः ये प्रथमं संस्कृतं पठन्ति ते प्रश्नं पृच्छन्ति किमर्थं पत्नी तु स्त्रीलिङ्गे एव भवेत् कथं तस्य पुल्लिङ्गे शब्दः अस्ति नपुंसके शब्दः अस्ति इति परन्तु तथा एव अस्ति संस्कृते तथा एव अस्ति modern language धाराः इति बहुवचनरूपं it is not letting me type धारः for some reason
वस्तुतः दाराः इत्येव प्रयुज्यते अकार्डिङ्ग् टु संस्कृतं रूल्स् सम् कार्नर् केस् the only the bahuvachana form of dara can be used kimapi niyamah asti अस्तु अग्रे गच्छामः अत्र प्रश्नाः सन्ति महोदय एतत् दाराः अस्ति अपि तु धाराः अहं चिन्तयामि दाराः अस्ति किं धाराः धाराः नाम पत्नी अथवा अहं चिन्तयामि अल्पप्राण दाराः ओ एवम् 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 अस्तु अस्तु अहं दाराः इत्येव चिन्तितवान् एकनिमिषम् दाराः वैफ् इति किमपि अस्ति अस्तु अत्र किमपि न सूच्यते धारा इति एकनिमिषम् ओ एवम् अस्तु अस्तु वैफ् दारः उत्तमं धन्यवादः महोदय अहमपि न ज्ञातवान् दाराः दाराः परन्तु पश्यन्तु मेल् प्लूरल् वैफ् एकवचने दारः अस्ति वा अस्ति परन्तु बहुवचने एव प्रयुज्यते there is some rule अस्तु उत्तमम् इदानीम् अस्मिन् सुभाषिते प्रश्नाः सन्ति वा नो चेत् अग्रे गच्छामः अग्रे अस्तु इतोपि एकमेव अस्ति एकम् एतदपि समापयामः इदानीं कः पठितुम् इच्छति शारदा महोदय भवती पठितुम् इच्छति वा कृपया पठतु प्रधानं प्रच्छन्नं गृहम् उपागते सम्भ्रमविधिः प्रियं कृत्वा मौनं सदसि कथनं च अपि उपकृते अनुत्सेकः लक्ष्म्यां निरभिभवसाराः परकथाः तथां केनो दृष्टं केन उद्दिष्टम् उद्दिष्टं विषमं असिधारा घृतम् इवं असिधारा व्रतम् इदम् ओके अस्तु तर्हि अर्थं वक्तुं शक्नोति वा प्रदानं प्रच्छन्नम् इत्युक्ते किम् प्रदानम् इस् चैरिटी प्रदानं चैरिटी अस्तु प्रच्छन्नम् इत्युक्ते इदानीं वयं आच्छादनम् इति वदामः किल फार् कवरिङ्ग् प्रच्छन्नम् इत्युक्ते साक्षात् न
that is who in a concealed manner iti arthah. Prachannam. They won't declare. They won't declare that they are. Satya udara rinam na kathayati. Satyam. अस्तु अनन्तरं अस्तु प्रदानं प्रच्छन्नं तत्र शारदा महोदय उक्तवती तेषाम् उदार चरितं न दर्शयन्ति they don't अथवा उदार कार्याणि न दर्शयन्ति they don't show their deeds right their good deeds अत्र प्रदानं प्रच्छन्नम् इत्युक्ते साक्षात् concealed donation concealed danam iti arthah concealed ityukte अन्येषां न वदामः anonymous सत्यं रकम् उपगते सम्भ्रमविधिः अतिथिकार्यं क्रियते अतिथिकार्यं क्रियते गृहं गतवन्तं जनायै सत्यम् आम् गतवन्तं जनायै अतिथिकार्यं करोति उत्तमं प्रायः भ्रमः इत्युक्ते कन्फ्यूषन् इति वयं वदामः सम्भ्रमः अपि तस्मिन्नेव अर्थे कन्फ्यूषन् इति परन्तु तत्र भ्रमः अस्तु क्षम्यताम् अत्र भ्रमति इत्युक्ते अटति वाण्डर्स् अथवा रोम्स् अबौट् तस्मिन्नेव अर्थे अपि मनसः भ्रमः इत्युक्ते कन्फ्यूषन् आफ् द मैण्ड् तस्मिन् अर्थे अपि भ्रमः इति उपयुज्यते परन्तु अत्र सम्भ्रमः इत्युक्ते ये भ्रमन्ति तेभ्यः विधिः the prescribed duties सम्भ्रमः इत्युक्ते ये अतिथयः इति चिन्तयामः prescribed duties सम्भ्रमविधिः सत्यं for the अतिथिस् अस्तु अनन्तरं प्रियं कृत्वा मौनं प्रियं कृत्वा मौनं so when they do favor they will not show it out they मौनेन प्रियं करोति मौनेन वात्सल्यं दर्शयति उत्तमं वात्सल्यं दर्शयति सदसि कथनं च उपकृते कथनं च अपि उपकृते sadasi katanam if they are done favor by other they will be declaring it that is they will how to say satyam अन्ये कृतानां कार्यं सदसि कथयति उत्तमम् अन्यैः कृतं कार्यं अन्यैः कृतं कार्यं सदसि कथयति अनुत्साहः लक्ष्म्याम् अनुत्सेकः लक्ष्म्याम् they will not boast of their wealth satyam what is it अनुत्सेकः modesty एवं विनता अथवा विनम्रता परन्तु लक्ष्म्यां धनं यद्यपि लक्ष्म्यां अत्र सर्वत्र पश्यन्तु सप्तमी विभक्ते प्रयोगः अस्तु लक्ष्म्याम् इत्युक्ते
in the Lakshmyam Sati api chintayitum shaknumaha. When they have wealth, तथापि अनुत्सेकः यः भवति इति अस्तु अग्रे नरभि भवसाराः परकथाः they are not interested about others matters. That is how to say it in अन्य विषये न चिन्तनं करोति चिन्तनं न करोति सत्यम् एकनिमिषम् अत्र अन्येषां विषये अत्र लिखितमस्ति never criticizing others. Never criticizing others, yeah. Parakathaah. When talking about Nirabhi Bhavasaraha, what is that? तत् एकनिमिषम्. Not criticizing, I guess. Nirabhi Bhavasaraha. Not criticizing. डिस्रिगार्ड् अनादारः तर्हि आदरं प्रदर्शयन्ति परकथासु आदरं प्रदर्शयन्ति never criticizing अस्तु तथा केन उद्दिष्टं धारा अत्र असिधाराव्रतम् इत्युक्ते किं भवन्तः जानन्ति वा? कठिन तपस्सः कठिन तपसः आम् yes I get to remember walking on the edge of the word. Is it like that? सत्यं असिधारा इत्युक्ते the edge of a knife sword इति चिन्तयितुं शक्नुमः असिधारा व्रत इत्युक्ते means walking on it. It is that kind of vratam where one walks on the edge of a sword tata edge of something knife asi referred to sword, is it? Vishamam asi, yeah. Vishamam asi dhara vratam idam. Asi dhara atra satyam asi dhara Dhara. Asi means edge, is it? Asi and dhara edge. Asi इत्युक्ते sword इति चिन्तयामि धारा edge इति अत्र लिखितमस्ति. Yes, asi sword dhara. Okay. Asi किम् इति पश्यामः. Sword. Asi. Yes. अस्तु विषमम् इत्युक्ते किम्? Difficult, right? Difficult. प्रादेशिकभाषासु प्रायः अपराः अर्थाः उत्पन्नाः भवन्ति परन्तु संस्कृते विषम इत्युक्ते कठिन इति विषमम् इदम् असिधारा व्रतवत् इदं विषमं कार्यं केन उद्दिष्टं सतां केन उद्दिष्टम् इति सताम् इत्युक्ते किम्? Good people. सत्यं सतां केन उद्दिष्टं? Who prescribed this, right? For these people who prescribe all these qualities. For these people who prescribe all these qualities. Because they are adorned with all these qualities and who has prescribed all these qualities. Uddishtam.
See, dhara is edge then, right? Dhara is edge. Knife Dhara edge. सत्यम् उद्दिष्टम् अस्तु केन उद्दिष्टं केन दर्शितं who pointed who told them who guided them evam to this who has prescribed this discipline to noble men astu अस्तु उत्तमं धन्यवादः उत्तमं कार्यं शारदा महोदय अत्र अस्तु वयं प्रायः अध्यायचतुष्टयं सुभाषितानि समापितवन्तः इदानीं पञ्चम अध्यायस्य सुभाषितम् अग्रिमवर्गात् आरभ्य वयं कुर्मः परन्तु इदानीं एकं कर्तुम् इच्छामि अपरम् अभ्यासं कुर्मः तत्र कृपया पृच्छतु if they asked to write the meaning pradhanam prachannam so should we do Anvaya Rachana or we will just write it in English the meaning Anvaya Rachana sampurna na avashyaki subhashitaनां कृते अन्वय रचना इति सर्वं वयं कुर्याम इति नियमः नास्ति प्रायः किं क्रियते इत्युक्ते सन्धिविच्छेदं अपि च अत्र तु अन्वयः क्रियते परन्तु सर्वत्र न क्रियते इदानीम् उदाहरणार्थम् अत्र तु अन्वयः न क्रियते पश्यन्तु अत्र यत् सुभाषितमस्ति तत्र न क्रियते अतः भवन्तः किं कुर्वन्तु तात्पर्यमेव अत्र मुख्यः अंशः तात्पर्यम् आङ्ग्लभाषायाम् अथवा अस्तु संस्कृतभाषायां कथं लिखामः इति न जानामि प्रायः एतेषां सर्वेषां पर्याय शब्दान् जानन्ति चेत् तान् उपयुज्य लेखितुं शक्नुवन्ति परन्तु तात्पर्यम् आङ्ग्लभाषायां लिखन्ति चेत् पर्याप्तम् अतः सन्धि विभजनं कुर्वन्तु तदनन्तरम् अर्थं लिखन्तु तावद् पर्याप्तम् इति अहं चिन्तयामि अत्र प्रतिपदार्थः अन्वयम् and then sandhi अन्वयम् and तात्पर्य सत्यम् अन्वयः आवश्यकः न इति चिन्तयामि यतः अत्र सर्वत्र अन्वयः न क्रियते केषुचित् सन्दर्भेषु एव क्रियते अत्र उदाहरणं सन्धिः तात्पर्यम् अस्तु प्रतिपदार्थः अस्तु एतदपि लेखितुं शक्नुमः यदि भवन्तः शक्नुवन्ति प्रतिपदार्थम् अपि लेखितुं शक्नुमः परन्तु एतदपि आङ्ग्लभाषायां लेखितुं शक्नुमः वा आम् आङ्ग्लभाषायाम् एव आङ्ग्लभाषायाम् अतः आम् निश्चयेन भवन्तः सन्धिविभजनं कृत्वा लिखन्तु तदनन्तरं तात्पर्यं लिखन्तु समयः अस्ति चेत् प्रतिपदार्थं लिखन्तु परन्तु एषः आवश्यकः नास्ति इति चिन्तयामि मुख्यः अंशः तु तात्पर्यम् एव अस्तु अत्र सर्वत्र पश्यन्तु अन्वयः इति न दत्तः नास्ति प्रायः सन्धिविभजनं तात्पर्यम् अपि च प्रतिपदार्थमेव दीयते अस्तु अस्तु आम् आम् प्रतिपदार्थः दीयते इदानीं प्रश्नाः सन्ति वा अस्मिन् भागे वयम् अवशिष्टानि सुभाषितानि अग्रिमेषु वर्गेषु समापयामः इदानीं वयं किं कुर्मः भगवद्गीतायाः प्रथमे अध्याये प्रथमस्य अध्यायस्य श्लोकानाम् अन्वयं वयं कृतवन्तः आस्म इदानीं तद् अग्रे नयामः परन्तु एकं श्लोकं विशेषतया अहम् अद्य कर्तुम् इच्छामि अन्वयरचनां कर्तुम् इच्छामि तद् पूर्वं वयं पुनरवलोकनं कुर्मः प्रथमे
अध्याये किं किम् अभवत् एतावत् पर्यन्तं किं किम् अभवत् इति वयं पश्यामः। अत्र कथं श्लोकान् अस्तु, वस्तुतः प्रथमश्लोकद्वयम् अस्माकं पुस्तके नास्ति, परन्तु भवन्तः जानन्ति प्रथमः श्लोकः अस्ति धर्मक्षेत्रे कुरुक्षेत्रे समवेताः युयुत्सवः मामकाः पाण्डवाश्चैव किम् अकुर्वत सञ्जय इति धृतराष्ट्रः पृच्छति। हे सञ्जय, धर्मक्षेत्रे समवेताः इत्युक्ते असेम्बल्ड्, युयुत्सवः, मामकाः इत्युक्ते मदीयाः, मै चिल्ड्रन्, पाण्डवाः च किम् अकुर्वन् इति, अकुर्वत इत्युक्ते अकुर्वन् इति सः पृच्छति। तदर्थं सञ्जयः उत्तरयति, सञ्जयः उत्तरं ददाति। किं सः वदति? दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनम् अब्रवीत्। इत्युक्ते अत्र राजा दुर्योधनः आचार्यम् उपसंगम्य, आचार्यम् इत्युक्ते तस्य आचार्यः अस्ति द्रोणाचार्यः, आचार्यम् उपसंगम्य सः अब्रवीत्, सः अवदत्। किम् अवदत्? अस्तु, दृष्ट्वा पाण्डवानीकं व्यूढं दृष्ट्वा, आफ्टर् सीइंग द असेम्बल्ड आर्मी ऑफ द पाण्डवास्, सत्यं, राजा दुर्योधनः तस्य आचार्यं द्रोणम् उपगत्य एतद् वचनम् एतद् अब्रवीत्। किम् अब्रवीत् इत्युक्ते पश्य एतां पाण्डुपुत्राणां महती आचार्य महतीं चमुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता इति सः वदति। अस्तु, इदानीं पश्य हे गुरो, हे आचार्य, पश्य पाण्डवानां चमुं पश्य, महतीं चमुं पश्य, यत् द्रुपदपुत्रेण तव शिष्येन धीमता, आम् आम्, धीमता तव शिष्येन द्रुपदपुत्रेण, सत्यं सत्यं, arrayed for battle by धीमता धृष्टद्युम्न, headed by धृष्टद्युम्न, क्षम्यतां, द्रुपदपुत्रेण धृष्टद्युम्नेन। अस्तु, अत्र शूराः महेश्वासाः भीमार्जुनसमाः युधि युयुधानः विराटश्च द्रुपदश्च महारथः। he is describing the army, सः वर्णयति पाण्डवव्यूढां वर्णयति। कीदृशी व्यूढा इत्युक्ते भीमार्जुनसमाः युधि, in battle equivalent to Bhima-Arjuna, Maheshwasaha Shuraha warriors like Yuyudhana, Virataha, Drupadaha cha Maharataha evam santi. एवमेव दृष्टकेतुः दृष्टकेतुः चेकितानः काशीराजः वीर्यवान् पुरुजित् कुन्तिभोजः शैब्यः नरपुङ्गवः युधामन्युः च विक्रान्तः उत्तमौजाः वीर्यवान्। एवं बहवः योद्धारः सन्ति, बहवः शूराः सन्ति पाण्डव व्यूढायाम् इति। सौभद्रः द्रौपदेयाः च सर्वे एव महारथाः इति सः वदति। इदानीं पाण्डवव्यूढायाः वर्णनं समाप्तम्। इदानीम् अस्माकम् इत्युक्ते दुर्योधनस्य कौरवाणां किं व्यूढां वर्णयति सः। अस्माकं तु विशिष्टाः ये तान् निबोध द्विजोत्तम। हे द्विजोत्तम, अस्माकं विशिष्टाः निबोध। नायकाः मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते तव कृते अहं वदामि। मम सैन्यस्य नायकाः के इति
अहम् इदानीं वदामि संज्ञार्थं फॉर इंट्रोडक्शन भवान् भीष्मः च कर्णः च कृपः च समितिञ्जयः अश्वत्थामा विकर्णः च सौमदत्तिः तथैव च इति एवम् अस्माकं व्यूढायां सन्ति अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रपरायणाः सर्वे युद्धविशारदाः अत्र आगताः सन्ति एवं मम कृते बहवः मदर्थे मम कृते बहवः अत्र शूराः सन्ति ये त्यक्तजीविताः those who have अस्तु those who have given up their lives इति अर्थः परन्तु those who are willing to give up their lives इति अर्थः for me इति नाना शस्त्र who are skilled in many types of शस्त्र एवं इदानीं तोलनं करोति दुर्योधनः तोलनं करोति कौरवाणां किं आर्मी अपि च पाण्डवानां व्यूढा अस्ति तयोः तोलनं करोति he is comparing अपर्याप्तं तद् अस्माकं बलं भीष्माभिरक्षितम् अपर्याप्तम् इत्युक्ते अनबाउंडेड अनलिमिटेड अस्माकं बलं भीष्म अभिरक्षितं पर्याप्तं तु एतेषां बलं भीमाभिरक्षितं देयर बलम इज पर्याप्तं इत्युक्ते लिमिटेड इति अर्थः परन्तु केचन वदन्ति enough also here it is limited केचन वदन्ति दुर्योधनः जानाति यत् पाण्डवानां सेना तस्य सेनस्य अपेक्षया इतोपि किं बलवती अस्ति इति सः जानाति अतः एव सः वदति पर्याप्तं तेषां सेना पर्याप्ता अस्ति देयर सेना sufficient whereas ours is insufficient इति केचन वदन्ति अपर्याप्तम् इत्युक्ते insufficient अपि च unlimited द्वयोः अर्थयोः अस्ति तस्य उपयोगः because in our exam you keep on telling us paryaptam so we remember that paryaptam very well padartham rachana paryaptam annaya rachana is not needed so we know that paryaptam only अस्तु एवं सः वदति अग्रे किं वदति अयनेषु च सर्वेषु यथा भागम् अवस्थिताः भीष्मम् एव अभिरक्षन्तु भवन्तः सर्वे एव हि इति इदानीं सः किं he is giving orders आदेशं ददाति तस्य सेनायाः कृते आदेशं ददाति किं सः वदति अयनेषु यथा भागम् अवस्थिताः भीष्ममेव अभिरक्षन्तु all of you protect भीष्म भवन्तः सर्वे एव हि इति सः वदति अनन्तरं तस्य सञ्जनयन् कुरुवृद्धः पितामहः सिंहनादं इदानीं सर्वे तत्र शङ्कान् अस्तु पश्यामः अहं तस्य रूपं न जानामि blowing the conch we can't say वादयन्ति तदपि वक्तुं शक्नुमः परन्तु blowing is a special word specific word दमन्ति अस्तु वादयन्ति वक्तुं शक्नुमः वादयन्ति इत्युक्ते you make it produce the sound तदपि सम्यक् एव परन्तु प्रायः शङ्खः अस्ति चेत् तत्र blowing इत्यस्य निमित्तं
विशिष्टः शब्दः इति प्रायः। अस्तु Thank you. तर्हि सिंहनादं विनद्य उच्चैः। अस्तु अत्र विनद्य नादं इति नदति lion like roar, right? Lion simhanadam. सत्यं शङ्खं दध्मौ प्रतापवान् शङ्ख दध्मौ इति लिट्लकाररूपं he did भूतकाले इति प्रयोगः। अस्तु एवं प्रत्येकं जनः तस्य शङ्खं वादयति इति अत्र ततः शङ्काश्च भैर्यश्च एवं सर्वेषां शङ्खानां नामानि अत्र दत्तानि सन्ति। Duryodhana is in a confused mode, in a depressed mode, so to make him Sanjanayan, to make him happy, because Bhishma is blowing the conch to make him feel enthusiastic. अस्तु अस्तु उत्तमम्। इदानीं एतदपि तस्य श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। एव्रिवन् ब्लू देयर कॉर्न्स। अतः माधवः इत्युक्ते श्रीकृष्णः, पाण्डवः च पाण्डवः अत्र अर्जुनः दिव्यौ शङ्खौ प्रदध्मतुः। प्रदध्मतुः इति द्विवचनं रूपं। दे आल्सो ब्लू देयर कॉर्न्स इति। पाञ्चजन्यं वयं जानीमः। पाञ्चजन्यम् इत्युक्ते कृष्णस्य शङ्खस्य नाम इति। ऋषिकेशः इति अर्जुनस्य शङ्खस्य नाम। देवदत्तं धनञ्जयः Devadatta is Arjuna. Hrishikesha is Krishna. Dhananjaya is Arjuna. Devadattam is his conch. Is his conch. सत्यं See, Hrishikesha is Krishna. Krishna blue Panchajanyam and Arjuna blue Devadatta. सत्यं क्षम्यताम्। आम् धनञ्जय देवदत्तं पौण्ड्रं दध्मौ महाशङ्खं Bhima Vrikodara. That's Bhima's. Poundram is Bhima's Shankha. उत्तमम्। अस्तु एवम् इदानीं वयं किम् एतद् अनन्तविजयं राजा कुन्ती। अस्तु इतोपि ते वदन्ति the conches are named Sugosha, Manipushpa, Manipushpaka इति सर्वं इतोपि जनाः वादयन्ति। अस्तु very detailed description of blowing the conch. काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नः विराटश्च सात्यकी च अपराजितः द्रुपदः द्रौपदेयाश्च सर्वशः सौभद्रः च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक्। शङ्खान् दद्मुः पृथक् पृथक्। एव्रिवन् सेपरेट्ली ब्लू देयर कॉन्शस् इति तावत् पर्यन्तम्। अस्तु एतदपि अस्तु भाग्या महोदय भवती एतद् वदति वा पठति वा? Sandhi with the Sandhi broken, or should we just say Sandhim vibhajya? Okay. Sa Ghoshaha Dhartarashtraanam Hridayani Saha Ghoshaha Dhartarashtraanam Ani Vyadarayat Nabhah cha Prithvim cha eva Tumulaha Anunadayan, right? Satyam. Yeah. So, okay. Evam atra yeah, listening to that sound, it Saha Goshaha Dhartarashtraanam Hridayani Vyadarayat. Vyadarayat ityukte literally tore apart iti arthaha, atra pierced iti dattam. Actually, in the
Word meaning they have given Shattered. Abhyanunadayan. Yeah, Abhyanunadayan. Tamil Abhyanunadayan. Abhyanunadayan. अस्तु अस्तु अभ्यनुनादः Thundering. अस्तु एवं एत अस्तु इदानीं एकनिमिषम् एतदेव वयं एतदेव अस्माभिः क्रियते इदानीं अस्तु इदानीम् एकनिमिषम् अत्र व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदम् आह महीपते so at this time अतः व्यवस्थितान् धार्तराष्ट्रान् दृष्ट्वा after seeing the assembled धार्तराष्ट्रान् कपिध्वजः इत्युक्ते कः अर्जुनः वा Yeah, one who has Kapi on his flag, right? Hanuman on his flag, that's Arjuna. अस्तु कपिध्वजः प्रवृत्ते शस्त्रसम्पाते he प्रवर्तते प्रवृत्ते he commenced using the shastra dhanurudyamya Pandavah taking up the bow whatever Hrishikesham tada vakyam idam aha so he said these words to Hrishikesham Hrishikesham ityukte Krishna vakyamidam aha ityukte uktavan iti artha so Arjuna after all hearing all the conches everything saha seeing the Dhartarashtran he is saying to Krishna tas kim saha vadati iti idanim vayam pashyamah Arjunah uvacha Srenayor ubayor madhye ratham sthapaya mechyuta anantaram kim take him to I want to see be in the middle of fight with me Senayoho bayoho madhye ratham sthapaya achyuta me achyuta my ratham mama ratham Senayoho ubayoho Senayoho madhye sthapaya Actually, with the previous sloka, I have a doubt. Can you go back? The previous one. Hrishikesham tada vakyam idamaha. Why that Mahipate is there? Because Sanjaya is narrating it. Because Sanjaya is narrating to Dhritarashtra. He is referring to Dhritarashtra. No, but why is it Mahipate? Mahipatihi iti right? Prayaha. Yes. No, but Mahipate. Look. Sambodhana. He Mahipate iti. He Mahipate. He is Sambodhana. He is telling him. Sanjaya is telling Dhritarashtra. Okay. अस्ति एतद् वयं दृष्टवन्तः रथं स्थापय इदानीं किं सः वदति यावदेतान् निरीक्ष्य अहं तावत् एतान् निरीक्ष्य अहं योद्धुकामान् अवस्थितान् तैः मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे अस्तु अर्जुनः पृच्छति सेनयोरुभयोर्मध्ये रथं स्थापय तथा अहम् एतत् कर्तुं शक्नोमि यावत् एतान् निरीक्ष्य अहम् अस्तु अहं योद्धुकामान् अवस्थितान् निरीक्ष्य इति अहं निरीक्ष्य एतान् तावत् इत्युक्ते एतान्
एतान् योद्धुकामान् अवस्थितान् यावद् अहं निरीक्षे and then कैर्मया with whom मया सह मया सह रोद्धव्यं With whom am I to fight? With whom am I to fight? whom am I to fight? योद्धव्यम् अस्मिन् रणसमुद्रे कैः मया सह योद्धव्यम् कैः मया सह एवं एतावत् पर्यन्तं स्पष्टम् इति मन्ये इदानीं वयम् एतस्य अस्तु अस्तु एतदपि वयं कुर्मः अस्तु कोऽपि पठति वा एतं श्लोकं योत्स्यमानान् अवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः किं वेङ्कटरमण महोदय योत्स्यमानान् अवेक्षेऽहं सत्यं योत्स्यमानान् अनवेक्षेऽहं योत्स्यमानान् अवेक्षे अहं य एते अत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः यः एत्रे एत्रे कुत्र वेर् इस् इट् एते अत्र एते अत्र यः निरीक्ष्य अहं ये क्षम्यतां यकारलोपः भवति एते विसर्गलोपः एकारस्य लोपः क्षम्यताम् एकारस्य लोपः भवति तत्र किं लोपशाकल्यस्य इति किल आम् तत्र ये एते बिकास् य एते इति अस्तु धृतराष्ट्रस्य दुर्बुद्धेः प्रियचिकीर्षवः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे धार्तराष्ट्रस्य दुर्बुद्धेः प्रियचिकीर्षवः इत्युक्ते wishing to please सत्यं सत्यं प्रियचिकीर्षवः इत्युक्ते विशिङ्ग् टु प्लीस् चिकीर्षवः इत्युक्ते विशिङ्ग् अत्र सन्नन्तरूपम् इति अस्ति व्याकरणे चिकीर्षति इति वाण्टिङ्ग् टु डु कर्तुम् इच्छति इत्युक्ते चिकीर्षति पठितुम् इच्छति पिपठिष्यति गन्तुम् इच्छति जिगमिष्यति एवं रूपाणि सन्ति अत्र चिकीर्षवः प्रियचिकीर्षवः प्रियं कर्तुं चिकीर्षवः सन्ति अत्र चिकीर्षुः इति एकवचनरूपं चिकीर्षुः चिकीर्षवः इति बहुवचनरूपं ये अत्र समागताः योत्स्यमानान् अवेक्षे अहं ये अत्र एते अत्र समागताः कीदृशः इत्युक्ते प्रियचिकीर्षवः धार्तराष्ट्रस्य दुर्बुद्धेः प्रियचिकीर्षवः those who want to please the दुर्बुद्धि of the धार्तराष्ट्र एवम् अहम् अवेक्षे अहं द्रष्टुम् इच्छामि इति अर्जुनः वदति. So take the chariot to the middle so I can see all of these people. Iti saha vadati. Idanim. No, man, it's the theory of what strings. Durbuddehe is it Saptami? Durbuddehe, na. Visheshanam for Dhartarashtra. Na. Durbuddehe. It's a Visheshanam for Dhartarashtra. Okay. Durbuddehe Dhartarashtrasya. Astu. No, it is Shashti, right? Shashti. Okay. Durbuddihi Dhartarashtraha. Durbuddehe Dhartarashtrasya. Iti. Visheshya bhavah. Astu. Idanim. Etasya shlokasya vayam अन्वयरचनां कुर्मः. एतस्य श्लोकस्य अस्तु कः वा का पठितुम् इच्छति प्रथमम् अहं पठामि. अस्तु हेमा महोदय भवती पठतु.
Sanjaya uvacha एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्. एकनिमिषम्. एतदपि कृपया पठतु. भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति. उत्तमम्. इदानीं श्लोकद्वयस्य एव अन्वयरचनां वयं कर्तुं शक्नुमः, बिकास् दे आर् टुगेदर्. अतः अस्तु, प्रथमं एतस्य वाक्यस्य अन्वयरचनां करोतु. ऋषिकेशः एव मुक्तः गुडाकेशेन एव मुक्तः ऋषिकेशः. First is Bharata, he is addressing him. Gudakeshena eva mukto Hrishikeshah senayor ubyor madhye ratottamam sthapayitva. उत्तमम्. सत्यं सत्यं, परन्तु एव मुक्तः गुडाकेशेन एव मुक्तः ऋषिकेशः. अत्र पश्यन्तु, this is the usage I wanted to highlight. गुडाकेशेन एवं ऋषिकेश गुडाकेशेन ऋषिकेशः एवं मुक्तः. एवं ऋषिकेशः किं सेनयोरुभयोर्मध्ये रथोत्तमं स्थापयित्वा इति. That's told by Arjuna. एकनिमिषं, किम् अभवत्? हेमा महोदय गतवती इति चिन्तयामि. ओ न भवती. अस्तु, एवम् उक्तः ऋषिकेशः. एवम् इत्युक्ते किम्? प्रथमे सः वदति किल, सेनयोरुभयोर्मध्ये रथं स्थापय इति. So उसका कंटिन्यूएशन ऑफ तस्य अनुवृत्तिः. Sorry, I'm switching over to Hindi. I'm very sorry. चिन्तामस्तु. तत्र गुडाकेशेन Arjuna. Gudakesha means who has conquered sleep. Conquered senses. Sleep. Hrishikesha is conquered senses. Gudakesha, I think, is conquered sleep. Sleep, yeah, that's correct. Sleep, I think. Arjuna. Astu. Lakshmana is also Gudakesha. Satyam. So many Gudakeshas are there, I am not. Astu. Sometimes even we become. Sorry. Satyam. ऋषिकेशः अस्ति. ऋषिकेशः इत्युक्ते श्रीकृष्णः. अत्र पश्यन्तु, क्ता प्रत्ययस्य प्रयोगः. उक्तः इति. वस्तुतः गुडाकेशः एव अस्मिन् इन् दिस् फ्राग्मेण्ट् गुडाकेशः वदति ऋषिकेशं प्रति उक्तवान्. सो तादृशः ऋषिकेशः एवं गुडाकेशेन एवं उक्तः ऋषिकेशः. Hrishikesha, who was told thus by Gudakesha, by Arjuna. Sri Krishna, who was told thus by Arjuna previously. अत्र पश्यन्तु, अत्र क्ता प्रत्ययस्य प्रयोगम् अहं वर्णयितुम् इच्छामि. So this is a nice usage of ta pratyaya, where the Hrishikesha, even though he is the object of this entire sentence, in this particular fragment, he is the recipient of the action of speaking by Gudakesha. Ityukte the thus told by Arjuna. That's told. Krishna. Okay. Yeah, that's told. Thus told by Krishna. Thus told by Arjuna, Krishna.
did सः किं करोति श्रीकृष्णः रथं स्थापयति रथं स्थापयित्वा किं then he says भीष्मद्रोण प्रमुक्तः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान्. So this is what he said. He said ratam stapayitva, then he says, he put it in front of stapayitva uvacha partha pashya etan samavetan kurun iti bhishma drona pramukhatah sarvesham cha mahikshita iti. That iti comes in the end. Stapayitva Krishna uvacha. Hrishikesha uvacha, because that is there in the previous one. Stapayitva uvacha. Then within quotes, Partha pashya etan samavetan kurun. Then Bhishma Drona pramukhatah sarvesham cha mahikshitam iti. or the first one, samavetan kurun will come at the end. I think that Bhishma Drona Pramukhatah and all that goes that with will come before. Yes, Rathastha, yeah. He put it in front of them, right? The Ratham in front of them. Okay. अत्र सेनयोर उभयोर मध्ये भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षितां स्थापयित्वा सः उवाच he parked the chariot in the by Bhishma Drona Pramukhatah sarvesham by the or near the army led by Bhishma Drona and the other kings sarvesham mahikshita tatra rathotamam stapayitva uvacha tatra senayor ubayor madhye rathotamam stapayitva uvacha kim uvacha partha he partha etane samavetane kurun pashya iti uvacha. अस्तु वयम् अग्रिमेषु वर्गेषु कुर्मः प्रायः इतोपि श्लोकाः अस्माकं पुस्तके दत्ताः अन्वयरचनायाः विषये इतोपि श्लोकाः दत्ताः वयं पश्यामः परन्तु अद्य इदानीं समापयामः एतावता समापयामः अन्ते प्रश्नः वा the Bharata, there is one more Sambodhanam, no? Bharata. So he is telling Bharata and Partha. Bharata is again Sanjaya. That is Sanjaya is telling. Yeah, Sanjaya is addressing Dhritarashtra. This is quote within quotes. Satyam. He is Sanjaya is telling Dhritarashtra that Krishna is telling Arjuna like this. Within quotes, quote within quotes. Yeah. Okay. Tamil chalum avan apdi sonnanu ivan sonnanu like that, you know, so many we say like that. Sorry. And one more question. That Sarvagyaha, that last nya is there, no? How do I type it in Sanskrit? That English, what I should say? कुत्र भवती उट्टङ्कनं करोति आम् that Lexi logo some free software is there, no? अत्र प्रायः अस्तु it depends but usually J अपि च किमपि तत्र पञ्च इति न अस्ति किल पञ्च तद् कथम् अस्तु एकनिमिषम् अहम् अत्र दर्शयामि वस्तुतः न उत्तमः प्रश्नः अत्र न्या इति एतद् अपि च एतत् एवं भवति and that letter. Okay, thank you. इदानीं
अस्तु अहं किञ्चित् वक्तुम् इच्छामि विशिष्ट अंशान् वदामि so these are of course out of syllabus for shiksha परन्तु वयं लकाराणां विषये गत कक्षाद्वये पठितवन्तः स्मः तत्र कालवाचकलकाराः इति केचन लकाराः सन्ति कालवाचकलकाराः इत्युक्ते ये लकाराः कालं बोधयन्ति कालं दर्शयन्ति that which signifies the kala lat vartamane lang lung lit bhute bhutakale lut lrit lring lut lrit iti bhavishyat kale bhavishyati lring iti conditional it is a mixture of it is hypothetical past iti chintayitum shaknumah यदि श्रीकृष्णः भगवद्गीतां न अवदिष्यत् तर्हि अर्जुनः युद्धं न अकरिष्यत् he would not have fought iti hypothetical situations तत्र लृङ् लकारस्य प्रयोगं कुर्मः अनन्तरं वयं दृष्टवन्तः भाववाचकलकाराः इति केचन सन्ति they don't signify time but they signify some intent or spirit of the sentence mood iti लोट लकारः इम्पेरेटिव् आज्ञा वा प्रार्थनां दातुं उत्तीर्णः भवतु इति लिङ् लकारं लिङ् लकारः तु अस्तु तस्य बहवः अर्थाः सन्ति विधि संभावना टु डिनोट डायरेक्शन और अ पॉसिबिलिटी अद्य वृष्टिः भवेत् वृष्टिः भवति अथवा न भवति वयं न जानीमः इट् मे बी देर् इत्यस्मिन् अर्थे लिङ् लकारः अपि च आशीर्लिङ् अपि तस्मिन् एव अर्थे आशीर्वचनं दातुं एवं तदनन्तरं वयं लेट् लकारं दृष्टवन्तः किञ्चित् लेट् लकारः प्रायः अस्मिन् लौकिकसंस्कृते न उपयुज्यते अस्माकं प्रतिदिन व्यवहारे लेट् लकारस्य प्रयोगं न कुर्मः this is a sort of an ancient form that fell out of use even by the time of Panini अत्र रूपाणि सन्ति अहं यत् किम् उक्तवान् लेट् लकार इस् both कालवाचक and भाववाचक लकारः उदाहरणम् अहं यत् दत्तवान् तत्र it is important that you be here on time तत् you can compare with this other sentence it is important it अथवा it was important किमपि चिन्तयितुं शक्यते it was important that you were here on time अत्र एतद् तु वर्तमाने अथवा भविष्यति it gives a sense of vidhi अथवा hope अथवा direction it is similar in meaning to the lot and ling lakara eva parantu it was important that you were here on time atra past tense darshayitum अतः अत्र वस्तुतः आङ्ग्लभाषायाम् अत्र लेट् लकारस्य प्रयोगः एवम् अत्र if I were you be here यतः normal forms are I was परन्तु अत्र I were इति अत्र अस्ति so these are all forms of what is called subjunctive आङ्ग्लभाषायां लेट् लकारः इति वक्तुं शक्नुमः संस्कृतभाषायाम् अपि इदानीन्तनकाले लेट् लकारस्य ये अर्थाः सन्ति तेषां तेषु अर्थेषु लिङ् लकारस्य प्रयोगः अस्ति प्रायः विधिलिङ् लकारस्य प्रयोगः अस्ति कदाचित् लोट् लकारस्य प्रयोगः अपि अस्ति परन्तु लेट् लकारः तु एकः लकारः इति नास्ति इट् इस् नाट् अ ट्रेडिशनल लकार I said it is actually a collection of multiple lakaras so I searched some grammar books Vaidika Sanskritam books and I found this chart the late is a composite mood tatra present subjunctive imperfect subjunctive present conditionality bahuni rupani santi it is not a single lakara parantu evam santi idanim bhavat evam
मन्त्रेषु बहुत्र वयम् एतद् द्रष्टुं शक्नुमः। अहम् उक्तवान् तत्र धीमहि, प्रचोदयात्, करत्, एतत् सर्वं लेट् लकाररूपाणि एव सन्ति। दे एक्स्प्रेस् विश् आर् डिसैर् आर् होप्। अस्तु, एवं रूपाणि सन्ति, परन्तु वयम् इदानीन्तनकाले एतद् लौकिकसंस्कृते न उपयुञ्ज्महे इति। परन्तु ये वेदपठनं कुर्वन्ति तेषां बहु उपयोगाय भवति। In the Vedas, this subjunctive mood is very widely used. अतः भवन्तः वेदपठनं कर्तुम् इच्छन्ति चेत् एतद् ज्ञानं बहु उपयोगाय भवति इति। अस्तु, अत्र अस्माकं इन क्लास डॉक्यूमेंट इत्यस्मिन् अस्ति, ये रूपाणि ज्ञातुम् इच्छन्ति ते अत्र गत्वा जानीयुः। अस्तु, एतेन अद्य कक्षा समापनं कुर्मः। प्रश्नाः सन्ति चेत् कृपया कक्षायाः अनन्तरं पृच्छन्तु। अहम् इदानीं मङ्गलश्लोकं वदामि। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम। अस्तु, सर्वेभ्यो धन्यवादाः। अग्रिमे सप्ताहे महोदय, धन्यवादाः महोदय। लास्ट क्लास रेकॉर्डिंग इज अपलोडेड। अहं करिष्यामि। क्षम्यताम्, अहं विस्मरामि सर्वदा, परन्तु करिष्यामि, निश्चयेन करिष्यामि। अस्तु, धन्यवादाः। धन्यवादाः। अस्तु, प्रश्नाः न सन्ति चेत् वयं स्थगामः।